अथ श्री पृथ्वी ब्रह्मांड यात्रा महास्तोत्रम् पंचदशोऽध्यायः देवलोक प्राप्तिः। प्लूटो मार्ग समारभ्य दीर्घयात्रां धराधरा स्वसुतान् पालयामास प्रेम्णा मातेव सर्वदा। ग्रहपथान् समतिक्रम्य कालचक्रानुवर्तने लोकानां हिते कामार्थं सा बभ्राम महेशुभा। न केवलं जीवनार्थं न केवलं प्रजावृद्धये देवलोके प्रवेशाय यात्रेयमभवन्मुहुः। यदा संपूर्णता याते मानवलोकवर्त्मनि तदा स्वबालकान् सर्वान् नयत्युत्तमं मन्दिरम्। देवलोके ततो माता दिव्यदेहान् प्रयच्छति तेजसा पूर्णरूपाश्च शान्तन्निर्मलमानसान्। न तत्र व्याधियो घोराः न जरा न च वेदना न मृत्युर्भयदात्रे च सर्वं शान्तिमयं सुखम्। दिव्यदेह समायुक्ता सर्वे तेजो निभाः जना निर्मलाः प्रेम संपूर्णा सत्यधर्मपरायणाः। न तत्र द्वेष भावोस्ते न स्पर्धा न पराजयः सर्वे बन्धु समाः सन्तः सर्वे मित्रमयाः सदा। प्रेमेव जीवनं तेषां प्रेमेव परमं धनं प्रेमेव परमं ज्ञानं प्रेमेव परमं तपः। ज्ञानदीपे प्रकाशेन सर्वे सन्ति प्रकाशिताः अज्ञाने तमसो नाशः स्वयमेव प्रजायते। न तत्र मोहजालानि न संशय विकल्पनः सत्यं स्वयं प्रकाशं हि सर्वचित्तेषु राजते। न तत्र रोगिणो जन्तुरे वैद्यः कश्चित् देष्यते स्वस्थदेहाः सुखे सर्वे नित्यं हृष्टतनुजनाः। न तत्र भेषजं किञ्चित् किञ्चित् शालयोऽपि च प्रकृत्या निरुजाः सर्वे मातृकृपानुगृह्यताः। न तत्र लोभलुब्धत्वं न वित्तस्य परिग्रहः सन्तोषामृतपानेन तृप्ताः सर्वे निराशिषः। न तत्र क्रोधदाहोस्ते न हिंसा न च मत्सरः करुणेव प्रवहन्त्यत्र सर्वहृदयदहनेषु च। न तत्र युद्धे संरब्धो न शस्त्राणां प्रयोजनम् शान्तिरेव महाशक्तिरे जैनी सर्वदा स्थिता। न तत्र न्याय विवादो न न्यायालयमस्ति च धर्मो हृदयेषु सर्वेषां स्वभावेनैव तिष्ठति। न तत्र दण्डदाता च न साक्षी न च लेखकम् सत्यनिष्ठाः प्रजाः सर्वाः स्वयमेव व्यवस्थिताः। न तत्र भेदभावोस्ते न जातिर्न कुलो महान् पृथिवी मातुः सुताः सर्वे समभावेन वर्तते। एकं कुटुम्बमखिलं वसुधैव प्रतिष्ठिता स्नेहसूत्रेण बद्धाश्च नित्यं मोदन्ति मानवाः। नद्यः स्वच्छे जलोपेताः वनानि सुमनोहराः पर्वतान् रमणीयाश्च शोभन्ते दिव्यतेजसा।
वायुः शीतले सौगन्ध्यां सूर्यप्रभा मनोहराः सर्वतः सुखसम्पूर्णं देवलोकं विराजते गीतं नित्यं शुभं तत्र नृत्य नित्यं मनोरमम् हास्यं हर्षस्य सर्वत्र नित्यं जीवनभूषणम् बालाः वृद्धाश्च न दृश्यन्ते यौवनं सर्वदेहिनाम् तेजो रूपे मयं रूपं मातृदत्रं मनोहरम् एवं नीत्वां स्वकान् पुत्रान् पृथिवी माता दयामयी देवलोके प्रतिष्ठाप्य मोदते प्रेम निर्भरा मातो वाचे तदा प्रेम्णा शृणुध्वं मे वचः शुभम् सत्यं दया च शौचं च भूषणं मानवस्य वे अहिंसा करुणा शान्तिः सेवा मैत्री दमः शमः एते गुणा मया दत्ताः धारणीया प्रयत्नतः न धनं न च वैराज्यं न कीर्तिर्न कुलोद्भवः गुणेरेव मनुष्याणां मानमत्र प्रकल्प्यते यो हितं सर्वभूतानां मनसा कर्मणा गिरा स एव मम पुत्रोऽस्ति स एव मम वल्लभः यो ददाति परेभ्यश्च स्नेहमन्नं जलं तथा तं वहामि स्वयं नित्यं मातृस्नेहेन सर्वदा यः परेषां सुखे तुष्टो दुःखे दुःखितमानसः तस्य हृदये सदा वासं करोम्यहमन्यधिः न कदाचन कर्तव्यं परप्रीडां कथञ्चन परानन्दे प्रदानेन पूज्यते मानवो भुवि लोभमोहो परित्यज्य मदमानो विवर्जेत सरलं निर्मलं चित्तं देवलोकस्य कारणम् क्षमया भूषितं चित्तं सत्येन परिशोधितं दयया पूरितं हृदयं दिव्यलोकस्य मन्दिरम् ममेवाङ्के स्थिताः सर्वे न भेदो मम कस्यचित् एक एव ममात्मांशं सर्वभूतेषु संस्थितः यथा सूर्यः प्रकाशेन सर्वान् लोकान् समाश्रयेत् तथा प्रेम्णा समं सर्वान् पालयध्वं निरन्तरम् नाहं देशं न वा भाषा न वर्णं न कुलं भजे भक्तिं शीलं च पश्यामि हृदयस्य विशुद्धताम् समता मम धर्मोऽयं सर्वजीवहिते रतः यत्र मैत्री दया चैव तत्राहं नित्यं संस्थितः यदा पूर्णां भविष्यन्ति प्रेम ज्ञान दया गुणः तदा यूयं मया सार्धं देवलोकं गमिष्यतः न तत्र शोक संतापो न चिंता न च भीरुता आनन्दामृतधाराभिः सिञ्चन्ते सर्वमानवाः नित्यं गीतं नित्यहासो नित्यं सौख्यं निरामयम् नित्यं ज्ञाने प्रकाशश्च देवलोके विराजते कल्पवृक्षा मनोरम्या दिव्यपुष्प समन्विताः सर्वेभ्यः फलदा सन्तो नित्यं तत्र विराजते निर्मला सरितः पुण्या दिव्यगन्धे वहा शिवः पिबन्ति यत् सुधातुल्यं जलं सर्वे सुखान्विताः सर्वे सन्ते परस्परं बन्धवः प्रेम बन्धने न कश्चिदत्र वे शत्रुर्न कोऽपि परयिष्यते
अहो भाग्यं मनुष्याणां मदीयाः सन्ति ये सुताः तेषां कृते मया सर्वं ब्रह्माण्डं सञ्चरेष्यते इत्युक्ता करुणापूर्णा विश्वमाता वसुन्धरा आलिङ्ग्य स्वान् सुतान् सर्वान् आशिषं प्रददो शुभाम् सर्वे भवन्तु सौम्याश्च सर्वे सन्तु निरामया सर्वे भवन्तु विज्ञानः सर्वे सन्तु निरामया सर्वे सन्तु दयालवः सर्वे सन्तु जितेन्द्रियः सर्वे भवन्तु धर्मिष्ठा सर्वे सन्तु सुखिनः सदा देवलोके प्रवेशोऽयं न केवलं गतिः परा प्रेम ज्ञान समृद्धानां पूर्णतायाः पदं महते पृथिवी माता जगन्माता सर्वलोकैकधारिणी नयमां त्वत्पदं दिव्यं नमस्ते करुणामये इति पृथिवी ब्रह्मांड यात्रा महास्तोत्रे 15 देवलोके प्राप्तिर्नाम संपूर्णः। ओम पृथिवी देव्यै नमः। ओम धरा देव्यै नमः। ओम धरा देव्यै नमः। ओम धरा देव्यै नमः।